हिन्दूरूपे अचल अभय निर्गुण निराकारा, योग माया अर्ध मात्रा, विचरी भव पसारा. ओवाळुवारली श्री गणपती ओंकारा, पीतवर्ण अकार मात्रा, ब्रह्मा सुचकारा, उकार जे तुझ वर्ण रक्षसे अखिल चराचरा. ओवाळुवारली श्री गणपती ओंकारा, लीन करिसी रक्तवर्ण तू सकल जगमकारा, अनन्य शरणागत या दासा तव पदी दे धारा. तव चरणांचा वर्णाया मती दे आरे, अक्कल कोटी वास करुनिया, दाविले अघटित चर्या रे, लीला पाशे बद्ध करुनिया, तोडिले भव भया रे. जय नारायण यदुपती, जन उद्धर सिया नामे, जागृत होई आत्मय रामा, अनामा सचित सुखघन धामा. जगत अनादि खेळ सुरू झाला लोके, जागृत होई आत्मय रामा, सचित सुखधन धामा. ही अहं नशा उतराया लीना, ज्ञानामृत पाजाया, विधी हरिहरा ऐक्य पाहुनिया, दत्तात्रेया अवतरसी. जागृत होई आत्मय रामा, अनामा सचित सुखधन धामा. पाहुनिया दुर्मन दुर्बल जना, कळवळून ये प्रेमाचा पान्हा, स्वामी समर्था सद्गुरु राणा, माय अम्मा हृदयी धरिसी. होई आत्मया रामा, अनामा सचित सुखधन धामा. माये प्रेमे जागृत केले, शुभे निरे करू व्याकुळ झाले, पान्हा चोरीसी तुझ न भले, भ्रांती द्वैत विस्मृती नासी. जागृत होई आत्मया रामा, अनामा सचित सुखधन धामा. गुरु साक्षात परब्रह्मा, अखिल व्यापुनी उरलासी. जागृत होई आत्मया रामा, सचित सुखधन धामा. ब्रह्मानंदं परमसुखदं केवलं. द्विपाद चतुष्पाद प्राणिमात्राणां पशव दुग्ध उच्चाटन दोष करणी बाधा, चेटुक बाधा, भूत बाधा, प्रेत बाधा, पितृबाधा, जलदेवता, जलदेवता बाधा, कुलदेवता बाधा, पूर्व उच्चारित नवस देवता बाधा नाशार्थम मम सहित भारत महानगरे प्रचलित कृषिकर्म मध्ये सकल बीजरोपण द्वारा उत्तम यशसहित विपुल धनधान्य निर्माण सिद्ध्यर्थम कृषी कार्यमध्ये नैसर्गिक आपत्ती, अनावृष्टी, अतिवृष्टी, आवर्षण, भूमीमध्ये उत्खनित कूप वा उपनलिका मध्ये अखंड जलस्रोत वहन अस्य जलद्वारा उत्तम धनधान्य निर्माणार्थम पशूनां निर्वाहणार्थम समस्त नैसर्गिक अनुकूलता लाभार्थम मम सहित भारत देशे पालित समस्त पशुपक्षी जीवानां। अनैसर्गिक मृत्यू, अकाली रोगजंतू, सर्प, वृश्चिक, कीटक दंशनेन मृत्युभय निरासार्थम गृहे सहित भारत महानगरे नूतन धूपः प्रेष सुखकारक यशकारक लाभकारक सिद्ध्यर्थम नूतन जनित बालकानां जनन समये दारभ्य चिरकाल पर्यंतम नैरुज्य आरोग्य पूर्वक दीर्घायु लाभार्थम तथा च अग्निमध्ये वायुद्वारा जलमध्ये अपमृत्युभय निरासार्थम वाहन अपघात प्रवास निर्गमन मध्ये वाहन अपघात गृहात पर्वत वा अन्य स्थाने ऊर्ध्व पतनात मृत्युभय शीतकालात शीतवायू द्वारा मृत्यू उष्णकालात उष्माघात वर्षाकालात महापूर मध्ये मम सहित मम गृहे स्थित ग्राम शहर प्रांत देशमध्ये समस्त जीवाणां मृत्युभय सर्व नाशभय नाशार्थम तथा च मम गृहे गर्भवतीनां शरीरे चिर आरोग्य लाभपूर्वक गर्भमध्ये बालकानां वंश परंपरागत रोग बाधा परिहार जननात दुष्टरोग दुष्टयोग उपरी जनन यमल जनन विकृत जनन विकलांगता जनन दोष नाशार्थम मम गृहे भारत महानगरे सदोदित देवकार्य पितृकार्य अभ्यांगत सेवा संत सेवा संत सत्संग अतिथि सेवा मातृपितृ सेवा धर्म कार्य दान कार्य दीनदलित सेवा कार्य नित्य धर्म कार्य चरण आचरण कुलाचार आचरण कुलधर्म आचरण कुलदेवता अर्चन गुरुदेवता पाद्यपूजन गुरुमंत्र जप करण शिव विष्णू दुर्गा देवता तत्तत्समय वार्षिक मासिक उत्सव समय आचरण द्वारा सकल मंगल सिद्ध्यर्थम अमंगलता नाशार्थम ब्राह्मण गुरु शास्त्र वेद देव साधु निंदा बुद्धी नाशार्थम ब्राह्मण आचार्य वचनात समस्त श्री स्वामी समर्थ भक्तगण परिवार सहाय्यतेन यथाशक्ती यथा भक्ती यथा मिलित उपचार द्रव्ये सहित शिव पार्वती सहपरिवार प्रीत्यर्थ यथाशक्ती भक्ती पूर्वक शिव महारुद्र याग अनेक कुंडांमध्ये अहम। करिष्ये। नमस्कार करावा, पाणी सोडून द्यायचंय, परत हातात पाणी घ्यायचंय। तत्रादो निर्मतिया सिद्ध्यर्थम गणपती स्मरण करिष्ये। हात जोडावे, गणपतींचं स्मरण करावं। गणानंद्वा गणपती कुंभवामहे, प्रियानंद्वा प्रियपदी कुंभवामहे, निधीनंद्वा निधिपदी कुंभवामहे। वसो मम आमजानि गर्वदमहत्मजासि गर्वदम्प। ओम भूर्भुवः स्वाहा। गणेशाय नमो नमः। नमस्कारान् समर्पयामि, नमस्करोमि। दृशन्यदार्या उदयनं विश्वभू। शल्याना मुखास्यो न सुन्ना भव स्वाहा। स्वाहा नमो बाहुभ्यां तव धन्वने स्वाहा। विश्वदा अथो य। नमो हिरण्यभावे सेनान्यपते नमो स्वाहा। नमो रक्षभ्य हरिकेशभ्य पश्नां पते नमो स्वाहा। नमस्तस्मिजाय श्रीमते पतिनां पते नमो स्वाहा। नमो पुरुषाय विवेदिनानां पते नमो स्वाहा। नमो रतिभ्यो रतिभ्यश्च नमः स्वाहा। नमो रत्यभ्यो रतपतिभ्यश्च नमः स्वाहा। नमः सेनाभ्य सेनानिभ्यश्च नमः स्वाहा। नमो शत्रुभ्यो संरतृभ्यश्च नमः स्वाहा। नमः सक्षभ्य रतकारेभ्यश्च नमः स्वाहा। नमः कुलालेभ्यः। वर्षाय च वर्षाय च स्वाहा। हरियाय च तप्याय विष्णु सजोससे मावसन्तु वाङ्गिरा युष्मेर्वाजी विरागतम् शं मे मरणाद्भ्यो स्वाहा। येषां पुरुषाणामेषां पशूनामाभिर्मार्मो किञ्चना ममत स्वाहा। या देव शिवा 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 हवेशये शिवा रुद्रस्य तया। रुद्राय तपसे कपर्दिने क्षेत्राय प्रबलामयमति यथा न शमसद्पते चतुष्पदे विश्वं पुष्टं राम्य अस्मिन्नापुरं स्वाहा। दृढारो रतनो वयस्कृते क्षयशिवाय नमसा द्विदेवते यच्छं च योक्षमनुरायते पिता तदश्याम तव रुद्र प्रणीतौ स्वाहा। माणुमहन्तमुत माणवरभगं माणवुच्चिन्तमुत माणवुचितं माणवदिपितरं मोतमातरं प्रियामानस्तनुव रुद्र रिरिषा स्वाहा। मानस्तो कीर्तन। स्वामी मकाळी जय जय सद्गुरु स्वामी समर्था। आरती करू गुरु रे भगवान महिमा तव चरणांचा यावती देया रे। जानसी मणीचे सर्व समर्था विनवू किती भव रे। इतु केले दीन दयाळा नश तव पदंतरारे। जय जय सद्गुरु स्वामी समर्था। आरती करू रे भगवान महिमा तव चरणांचा वर्णायावती देया रे। जय रसियाश्रय श्रीलकाश्रय आरती अवधूता श्री प्रभुमणि रघुनाथानी सुरभ्रमकर्ता। जय रसियाश्रय श्रीलकाश्रय आरती। विष्णव प्रभाकरा ओंकार आरती श्री गणपती ओंकारा बिंदू रूपे अचल अभय निर्गुण निराकारा योग माया अयत मात्रा विजयी भव सारा ओंकार आरती श्री गणपती ओंकारा पीतवर्ण मकार मात्रा ब्रह्म सुरकारा उकार जीवत वर्ण रक्षसी अखिल चराचरा ओंकार आरती श्री गणपती ओंकारा लीन कैसी रक्तवर्ण तू सकल ममकारा अनन्य शरणागत ह्या दासा तव पदी देखारा ओंकार आरती श्री गणपती ओंकारा। जय जय सद्गुरु स्वामी समर्था आरती करू गुरुवर्या रे अगाध महिमा तव चरणांचा वर्णाया मती देया रे अक्कलकोटी वास करुनिया पूर्वे तुट गेली माते तुझा संगीताची पुरवणी जय देवी जय देवी गायत्री माते संभाळे ओवाळू जय प्रणवातीते जय आणि होय पडला घात राजन दैन्य भक्ती तुरला विवेक स्मरता तुला अवघी सकले हो पाप जय देवी गायत्री माते संभाळे ओवाळू जय प्रणवातीते जय देवी त्रिनेत्र पंचशिरे चंद्रकलांकुटाटे पद्माभ्य चक्रगदा कपालकाटे द्विपद्म अंकुश कशकर कमलासन स्थिते मोहानी वारुणी माते उद्धरी अंबाते जय देवी गायत्री माते सद्भावे उवाळू जय प्रणवातीते जय देवी दुर्गे दुर्गट भारी तुझ विण संसारी अनाथ नाथे अंबे करुणा विस्तारी वारी वारी जन्म मरणाचे वारी आई पडलो आता संकट निवारी जय देवी जय महिषासुरमर्दिनी सुरमरीश्वर वरे तारक संजीवनी जय देवी त्रिभुवन दोन्ही पादा तुझैसी नाही चारी समये परत पुनः काही सारी वार करिता पडलो प्रवाही ते तू भक्ता लागी पाप नाही जय देवी जय महिषासुरमर्दिनी सुरमरीश्वर वरदे तारक संजीवनी जय देवी प्रसन्न वदने प्रसन्न होशी निजदासा क्लेशापासून सोडी सोडी भवपाशा अंबे तुझ वाचू ओम हर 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 महादेव एकादश पुराण पंचा निर्गुण सर्वेश्वरा ओंकार अपरा परात्पर गुरु अंबा तुझा आसरा मूलाधार जगत प्रभू तुझी विना शक्ती शिव शक्ती शूर जग भरता जग भरता जग भरता जग भरता नमः नमस्ते अस्तु तन्मने बाहुभ्यां मुदते नमः स्वाहा। यात एषो शिवतमा शिवं बभूवते धनु शिवा शरव्या तव तयान रुद्र मृडय स्वाहा। याते रुद्र शिवा तनुरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्तामि चाकशीः स्वाहा। यामेषुं गिरिशन्तहस्ते विवर्षस्तवे शिवं गिरित्रतं गुरुमायिंसि पुरुषं जगत स्वाहा। शिवेन वचसा त्वा गिरिशा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत स्वाहा। अद्य ओचदधिवक्ता प्रथमो दैव्यो विशक अहिं च सर्वाङ्गजं वयं सर्वाश्च यातु धान्यः स्वाहा। असौ यस्ताम्रो अरुणौ तव प्रभुः सुमङ्गलः ये चेमान् रुद्रा अभितो दिक्षु वृषः सहस्रशो वैशाखं हेड ईमहे स्वाहा। असौ यौ सर्वति नीलग्रीवो विलोहिता उदैनं गोपादृषण् दृषण्णुधार्यः उदैनं विषभूतानि सदृष्टो मृडयातिना स्वाहा। नमो अस्तु नीलग्रीवाय सहस्राक्षाय विदुषे अतो य अस्य सत्त्वान्महं करं नमः स्वाहा। प्रमुञ्च धनुनस्तौ उभयोरात्नीर्योर्जां याश्च ते हस्त ईश्व पराता भगवो वप स्वाहा। अवतत्य धनुस्त्वं सहस्राक्षशतेषु दे निशीर्य शल्यानां मुखाशिवो नः सुमना भव स्वाहा। वेज्जं धनु कबर्दिनो विशल्यो बाणवाग्युत अणेशन्न शेषवाबुरस्य निषङ्गतिः स्वाहा। याते बभुवते धनुः तयास्मान् विश्वस्त्वमयक्ष्मया परिभुज स्वाहा। नमस्ते अस्मायुधायाणा तथाय धृष्णवे उभाभ्यां उतते नमो बाहुभ्यां तव धन्वणे स्वाहा। परिते धन्वणो हेतिरस्मानुगुणक्तु विश्वतः अथो य विशुधिस्तवारे अस्मन्निदेहि तम स्वाहा। नमो हिरण्यभावे सेनानिधिशां च पते नमः स्वाहा। नमो वृक्षभ्यो हरिकेशभ्यः पशूनां पतये नमो स्वाहा। नमः सत्पिञ्जराय त्विषीमते पतीनां पतये नमो स्वाहा। नमो बभ्लुषाय विव्याधिनयनानां पतये नमः स्वाहा। नमो हरिकेशाय उपदिने पुष्टानां पतये नमः स्वाहा। नमो भवस्य हेते जगतां पतये नमो स्वाहा। नमो रुद्राय तथा विणेक्षेत्राणां पतये नमो स्वाहा। नमः सूताय हनन्त्याय वनानां पतये नमो स्वाहा। नमो रोहिताय स्तपते वृक्षाणां पतये नमो स्वाहा। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो स्वाहा। नमो भुवन्ते वायुर्वस्कृताय औषधीनां पतये नमो स्वाहा। नमः उच्चकोशाय क्रन्दयते पतीनां पतये नमो स्वाहा। नमः कृष्णवीताय धावते सत्त्वानां पतये नमः स्वाहा। नमः समानाय निव्याधिना व्याधिनां पतये नमो स्वाहा। नमः ककुभाय निषङ्गिणे सेनानां पतये नमो स्वाहा। नमो निषङ्गिण विशुधिमते तस्कराणां पतये नमो स्वाहा। नमो वञ्चते परिवञ्चते स्थायुनां पतये नमो स्वाहा। नमो नीचरवे परिचायराण्यां पतये नमो स्वाहा। नमः सृगाविभ्यो जिगाग्नि सद्व्यमुष्णां पतये नमः स्वाहा। नमो असिमभ्यो नक्तं चरद्भ्यः प्रकृतानां पतये नमो स्वाहा। नमो विष्णुषिणे गिरिचराय कुलुचानां पतये नमो स्वाहा। नमो ईशमभ्यो धन्वाभ्यश्च नमो स्वाहा। नमः आतन्वान्यभ्यः प्रतिदधान्यभ्यश्च नमः स्वाहा। नमः आयच्छद्भ्यो विसृजभ्यश्च नमो स्वाहा। नमः सद्भ्यो विन्द्यभ्यश्च नमः स्वाहा। नमः आसीनेभ्यः शयानेभ्यश्च नमो स्वाहा। नमः स्वपद्भ्यो जाग्रद्भ्यश्च नमः स्वाहा। नमः तिष्ठद्भ्यो धावद्भ्यश्च नमो स्वाहा। नमः सभाभ्यः सभापतिभ्यश्च नमः स्वाहा। नमः अश्वभ्यो अश्वपतिभ्यश्च नमः स्वाहा। नमः व्याधिनेभ्यो विविदन्तिभ्यश्च नमः स्वाहा। नमः उग्नाभ्यश्च नमः स्वाहा। नमः कृत्स्यभ्यो गृत्सपतिभ्यश्च नमः स्वाहा। नमो रात्यभ्यो रातपतिभ्यश्च नमः स्वाहा। नमो गण्यभ्यो गणपतिभ्यश्च नमः स्वाहा। नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो स्वाहा। नमो महद्भ्यो शुल्लकेभ्यश्च नमः स्वाहा। नमो रथ्यभ्यो रथेभ्यश्च नमो स्वाहा। नमो रथ्यभ्यो रथपतिभ्यश्च नमः स्वाहा। नमो सेनाभ्यः सेनानिभ्यश्च नमो स्वाहा। नमः शत्रुभ्यः संग्रहितृभ्यश्च नमः स्वाहा। नमः तक्षभ्यो रथकारिभ्यश्च नमो स्वाहा। नमः कुलालेभ्यः अकर्मारेभ्यश्च नमः स्वाहा। नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च नमो स्वाहा। नमः ईशकृद्भ्यो धन्वकृद्भ्यश्च नमः स्वाहा। स्वाहा। नमो मृगयुभ्याश्वनिभ्यश्च नमः स्वाहा। नमः श्वपतिभ्यश्च नमः स्वाहा। नमः भवाय च रुद्राय च स्वाहा। नमः शर्वाय च पशुपतेय च स्वाहा। नमो नीलग्रीवाय च शितिकण्ठाय च स्वाहा। नमः कपर्दिने च पुलस्तये च स्वाहा। नमः कपर्दिने च व्यक्तकेशाय च स्वाहा। नमः सहस्राक्षाय च शतधन्वने च स्वाहा। नमो गिरिशाय च शिपिविष्टाय च स्वाहा। नमः मृडुष्टमाय चेषुमते च स्वाहा। नमो रस्वाय च वामनाय च स्वाहा। नमः बृहते च वर्षेशे च स्वाहा। नमो रुद्धाय च सरुद्गणे च स्वाहा। नमः अग्र्याय च प्रथमाय च स्वाहा। नमः आशवे चाजिराय च स्वाहा। नमः शीघ्रियाय च शिभ्याय च स्वाहा। नमः उर्व्याय च वस्वन्याय च स्वाहा। नमः श्रुतशाय च दिव्याय च स्वाहा। नमो ज्येष्ठाय च कनिष्ठाय च स्वाहा। नमः पूर्वजाय च प्रजाय च स्वाहा। नमो मध्यमाय च पगल्वाय च स्वाहा। नमो जगन्याय च उद्न्याय च स्वाहा। नमः सोभ्याय च प्रतिसर्याय च स्वाहा। नमो याम्याय च क्षम्याय च स्वाहा। नमो उर्वर्याय च कल्याय च स्वाहा। नमः श्लोक्याय च वसन्याय च स्वाहा। नमो वन्याय च कक्षाय च स्वाहा। नमः स्रवाय च प्रतिस्रवाय च स्वाहा। नमः आशिषेणाय चाशुरथाय च स्वाहा। नमः सूराय च विन्दते च स्वाहा। नमो वर्मिणे च वरुधिने च स्वाहा। नमो बिल्मिने च कवचिने च स्वाहा। नमः श्रुताय च श्रुतसेनाय च स्वाहा। नमः दन्दुभ्याय च हनन्याय च स्वाहा। नमो दुष्णवे च प्रभुषाय च स्वाहा। नमः दूताय च प्रहिताय च स्वाहा। नमो निषङ्गिणे चेषुधिमते च स्वाहा। नमस्तिष्णशवे चायुधिने च स्वाहा। नमः स्वायुधाय च सुधन्वने च स्वाहा। नमः श्रुत्याय च पथ्याय च स्वाहा। नमः काट्याय च निप्याय च स्वाहा। नमः शुद्ध्याय च सर्ष्याय च स्वाहा। नमो नाद्याय च वैशन्त्याय च स्वाहा। नमः कुप्याय च वट्याय च स्वाहा। नमः वर्षाय च वर्षाय च स्वाहा। नमो मेध्याय च विद्युताय च स्वाहा। नमः ऐक्याय च तप्याय च स्वाहा। नमो वात्याय च रश्मियाय च स्वाहा। नमो वास्तव्याय च वास्तुपाय च स्वाहा। नमः सोमाय च रुद्राय च स्वाहा। नमस्ताम्राय च अरुणाय च स्वाहा। नमः शङ्गाय च पशुपतेय च स्वाहा। नमः उग्राय च भीमाय च स्वाहा। नमो अग्रिवधाय च दुरेवधाय च स्वाहा। नमो हन्त्रे च हनियसे च स्वाहा। नमः वृक्षभ्यो हरिकेशभ्यो स्वाहा। नमस्ताराय स्वाहा। नमः शम्भवे च मयभवे च स्वाहा। नमः शङ्कराय च मयस्कराय च स्वाहा। नमः शिवाय च शिवतराय च स्वाहा। नमः तीर्थ्याय च कुल्याय च स्वाहा। नमः पार्याय च वर्याय च स्वाहा। नमः प्रतरणाय चोत्तरणाय च स्वाहा। नमः अतर्याचालाद्याय च स्वाहा। नमः षष्ट्याय च फेन्याय च स्वाहा। नमः सिकत्याय च प्रवयाय च स्वाहा। नमः हिरण्याय च प्रपत्याय च स्वाहा। नमः शीलाय च क्षयणाय च स्वाहा। नमः कपर्दिने च पुलस्तये च स्वाहा। नमः गोष्ठ्याय च गृह्याय च स्वाहा। नमः सल्प्याय च गेयाय च स्वाहा। नमः काट्याय च गंवरिष्ठाय च स्वाहा। नमो हृदयाय च निविष्टाय च स्वाहा। नमः पागुंसव्याय च रजशाय च स्वाहा। नमः शुष्याय च हरित्याय च स्वाहा। नमः लोप्याय चोलप्याय च स्वाहा। नमः उर्व्याय च सुर्म्याय च स्वाहा। नमः पर्ण्याय च पर्णशद्याय च स्वाहा। नमः पगुरमाणाय च विघ्नते च स्वाहा। नमः अक्थिदते च प्रक्थिदते च स्वाहा। नमो वागिर्यभ्यो देवानागुं हृदयभ्यो स्वाहा। नमः वीक्षणकेभ्यो देवानागुं हृदयभ्यो स्वाहा। नमो विचिन्वत्यभ्यो देवानागुं हृदयभ्यो स्वाहा। नमो विचिन्वत्यभ्यो देवानागुं हृदयभ्यो स्वाहा। नमः अणिहत्यभ्यो देवानागुं हृदयभ्यो स्वाहा। नमः अमिवत्यभ्यः देवानागुं हृदयभ्यो स्वाहा। द्रापे अन्धसस्पते दरिद्रनीललोहिता एषा पुरुषाणामाशा पशूनामाभिर्मारो मो एषा किञ्चना ममता स्वाहा। या ते रुद्र शिवा तणु शिवा विश्वः भेषजी शिवा रुद्रस्य भेषजी तया नो मृड जीवसे स्वाहा। इमाग्नो रुद्राय वसे कपर्दिने क्षयद्वि। धैर्याय प्रवरामहे मतिं यथा नाशमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं स्वाहा। मृडानो रुद्रतनो मयस्कृति क्षेदुर्याणमसा विधेमति ये चं च योश्च मनुराय जे पिता तदशमतो रुद्र प्रणीतौ स्वाहा। मानो महन्तमुतमानो अर्भकं मानो उक्षन्तमुतमानो उक्षितं मानो वदिहितरं मोतमातरं प्रियामानस्त्वनो रुद्रैषा स्वाहा। मानस्तकेतणे मान आयुषि मानुघोषि मानुघोषु मानु अश्वेषुरिषा विरन्मानो रुद्रभामितो वदिरः विष्मन्तो नमसा विधेमते स्वाहा। आरात्ते गोग्न उत पुरुषग्ने क्षयद्विराय सुन्नमस्मे ते अस्तु रक्षा च नो आदि च देव द्विधा च न शर्म यच्छद्विर्वः स्वाहा। स्तुतं गर्तसदं युवानं न मृगं न भीमपद्ममुग्रं मृडा चरित्रे रुद्रसमानो अन्यं त अस्मन्निवपन्तु सेनः स्वाहा। परिणो रुद्रस्य हेतिरुणक्तो परिवेशस्य दुर्मतिर्गायोः अवस्थिरामभगवद्रस्मनुष्वमिडवस्तोकाय तनयाय मृडया स्वाहा। मिळुष्टं शिवतं शिवो न सुमना भव परमे वृक्षायुधं निधाय कृतिं वसान आचर पिनाकं बिभृदा गै स्वाहा। विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतयो अन्यस्मन्निवपन्तु तः स्वाहा। सहस्राणि सहस्रदा बाहुस्तव हेतया तासामिषाणो भगवः पराचिना मुखाकृति स्वाहा। सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। अस्मिन् महत्तवेऽन्तरिक्षे भवानि तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। नीलग्रीवाः शितिकण्ठाः शर्वाधा क्षमाचरः तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। नीलग्रीवाः शितिकण्ठाः रुद्रा उपश्रितः तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहितः तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। ये भूतानामधिपतयो विशिखासा कपर्दिनः तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। ये अन्येषु विविदन्ति पात्रेषु पिबतो जनान् तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। ये पतापतिरक्षे वृद्धाय व्युधा तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। ये तीर्थानि प्रचरन्ते सृकावन्तो निषङ्गिनः तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। य एतावन्तश्च भूयांसश्च रुद्रा वितस्तिरे तेषां सहस्रयोजने वदन्वानि तन्मसि स्वाहा। नमो रुद्रभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषां मन्नं वातो वर्षमेषास्यभ्यो दश प्राचीर्दश दक्षिणादश प्रदिचिर्दशो दिचिर्दशो दास्यभ्यो नमस्ते नो मृडयन्तु देयं दिश्मो यश नो दृष्टि तं वोजं मे ददामि स्वाहा। ओम आग्ने नमः। नमस्ते अस्तु तन्मने बाहुभ्यां मुदते नमः स्वाहा। यात एषो शिवतमा शिवं बभूवते धनु शिवा शरव्याया तव तयानुरुद्र मृडय स्वाहा। या ते रुद्र शिवा तनुरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्तामयि स्वाहा। यामेषुं गिरिशन्तहस्ते विवर्षस्तवे शिवां गिरित्रतां गुरुमायिंसि पुरुषं जगत स्वाहा। शिवेन वचसा त्वा गिरिशा च वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत स्वाहा। अद्य ओचदधिवक्ता प्रथमो दैव्यो विशक अहिं च सर्वाङ्गजं वयं सर्वाश्च यातु धान्यः स्वाहा। असौ यस्ताम्रो अरुणौ तव प्रभुः सुमङ्गलः ये चेमान् रुद्रा अभितो दिक्षु श्रितः सहस्रशो वैशान् हेड ईमहे स्वाहा। असौ यौ सर्वति नीलग्रीवो विलोहिता उतैनं गोपादृषण्ण दृषण्णुधार्यः उतैनं विषभूतानि सदृष्टो मृडयातिना स्वाहा। नमो अस्तु नीलग्रीवाय सहस्राक्षाय विदुषे। अतो य अस्य सत्त्वान्मोहं करं नमः स्वाहा। प्रमुञ्च धन्वनस्तौ उभयोरात्निर्योर्जां याश्च ते हस्त ईश्व पराता भगवप स्वाहा। अवतत्य धनुस्त्वं सहस्राक्षशतेषु निशीर्य शल्यानां मुखाशिवो नः सुमना भव स्वाहा। वेज्जन्दनो कबर्दिनो विशल्यो बाणवाङ्गुत अणेशन्न शेषवाबुरस्य निषङ्गतिः स्वाहा। याते बभुवते धनुः तयास्मान् विश्वस्त्वमयक्ष्मया परिभुज स्वाहा। नमस्ते अस्मायुधायाणा तथाय दृष्टवे उभाभ्यां उतते नमो बाहुभ्यां तव। नमः दीर्घाय च मूल्याय च स्वाहा। नमः प्रतरणाय चोत्तरणाय च स्वाहा। नमः शशाय च फन्याय। गोग्नौत पुरुषग्नेक्षयदुराय सुन्नमस्वेति अस्तु रक्षाचनो आदि च देव प्रियतात्म शर्मय च दिवरा स्वाहा। त्वयि श्रुतं कर्तसदं युवानं मृगं भीममोपहतोग्रं मृडाजयित्रे रुद्रस्तवानो अन्यन्त्यात्मानि वपन्तु सेनाः स्वाहा। परिणो रुद्रस्य हे नमः पार्वती पतये हर हर महादेव। नमः पार्वती पतये हर हर महादेव। पूर्णादर्भिपरापदु सुपूर्णा पुनरापदु वष्णेवाभिक्रीडामः एकमोचनु शतक्रतु स्वाहा। ते नारळ अग्निकुंडामध्ये व्यवस्थित ठेवून द्यायचं आहे। हर हर महादेव। दादबकी दादबकी। सहस्रलोचन प्रवृत्त शेषरेक शेखर प्रचूल धूल धोरणि विदूसरान्वितीठभू भुजङ्गराजमालयानि मद्गजाटभूतक श्रीचिरा प्रबद्ध कन्दर स्मरक्षिरं पुरक्षिरं भवक्षिरं मकक्षिरं गजक्षिरां गजक्षिरं भक्तभक्षिं भजे। चंद्राय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्म।